मित्राणि नमो नमः। संस्कृतभारत्या सञ्चाल्यमानायाम् अभ्यासशृङ्खलायां कालबोधिनी इति पुस्तकस्य अभ्यासं वयं कुर्वन्तः आस्म। पूर्वोक्तानि सर्वाणि अपि परस्मैपदिरूपाणि। परस्मैपदिषु इव आत्मनेपदिषु अपि लङ्लकारे धातोः पूर्वम् अकारः भवति, किन्तु रूपाणि न समानानि। अन्ते इकारः न भवति। प्रथमपुरुषरूपाणि परिशीलयन्तु। वर्तते, अवर्तत, अवर्तन्त, कंपते, अकम्पत, अकम्पन्त, शङ्कते, अशङ्कत, अशङ्कन्त, मोदते, अमोदत, अमोदन्त, रोचते, अरोचत, अरोचन्त, सेवते, असेवत, असेवन्त। इदानीम् अभ्यासः। एतानि वाक्यानि लङ्लकारे परिवर्त्य लिखन्तु। यथा बालाः रमन्ते, एषः लट्लकारः। बालाः अरमन्त इति लङ्लकारः। एवम् अग्रे खगः डयते, खगः अडयत, स्त्रियः लज्जन्ते, स्त्रियः अलज्जन्त, ते सेवन्ते, ते असेवन्त, एषः खिद्यते, एषः अखिद्यत, छात्राः स्पर्धन्ते, छात्राः अस्पर्धन्त, रङ्गवल्ली शोभते, रङ्गवल्ली अशोभत, भक्तः लभते, भक्तः अलभत, ते शङ्कन्ते, ते अशङ्कन्त, दरिद्राः सहन्ते, दरिद्राः असहन्त, सज्जनाः स्पन्दन्ते, सज्जनाः अस्पन्दन्त, सस्यानि वर्धन्ते, सस्यानि अवर्धन्त, जनाः भाषन्ते, जनाः अभाषन्त। उत्तमपुरुषरूपाणि एतदनुसारम् ऊहितुं शक्यानि। तानि च यथा वन्दे, अवन्दे, अवन्दामहि, लभे, अलभे, अलभामहि, सेवे, असेवे, असेवामहि, रमे, अरमे, अरमामहि, खिद्ये, अखिद्ये, अखिद्यामहि, भाषे, अभाषे, अभाषामहि। प्रथमपुरुष एकवचन बहुवचनरूपं दृष्ट्वा लङ्लकारे उत्तमपुरुषवाक्यानि लिखन्तु। यथा वर्धते, अहम् अवर्धे, वयम् अवर्धामहि, मोदन्ते, अहम् अमोदे, वयम् अमोदामहि, शङ्कते, अहम् अशङ्के, वयम् अशङ्कामहि, सेवन्ते, अहम् असेवे, वयम् असेवामहि, डयते, अहम् अडये, वयम् अडयामहि, लज्जन्ते, अहम् अलज्जे,
वयम् अलज्जामहि सहन्ते अहम् असहे वयम् असहामहि भाषते अहम् अभाषे वयम् अभाषामहि स्पर्धन्ते अहम् अस्पर्धे वयम् अस्पर्धामहि चेष्टन्ते अहम् अचेष्टे वयम् अचेष्टामहि स्पन्दते अहम् अस्पन्दे वयम् अस्पन्दामहि वयम् अग्रिमे पाठे मेलिष्यामः। नमो नमः।